तो अरहतो सम्मा सम्बुद्दस्स इतिपिसो भगवा अरहं सम्मा सम्बुद्धो विद्याचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरुष धम्म सारथि सत्ता देव मनुस्सानं बुद्धो भगवाति स्वाक्कातो भगवता धम्मो संदिष्टिको अकालिको एहिपस्सिको ओपनयिको पश्चात्तं वेदितव्यो विඤ्ඤोहि सुपटिपन्नो भगवतो सावक संघो जुपटिपन्नो भगवतो सावक संघो न्यायपटिपन्नो भगवतो सावक संघो सामीचि पटिपन्नो भगवतो सावक संघो यदिदं चत्तारि पुरुष युगानि अष्टपुरुष पुद्गला एष भगवतो सावक संघो पाहुनेयो दक्षिणेयो अंजलि करणीयो अनुत्तरं पुण्यकीर्तं लोकस्साधि एतेन सच्चवज्जेन पातु तं रत्नत्रयम् एतेन सच्चवज्जेन पातु तं रत्नत्रयम् एतेन सच्चवज्जेन पातु तं रत्नत्रयम् यं किञ्चिवित्तं इदवाहुरं वा सर्गेषु आयं रत्नं पनीतं ननो समन्वत्ति तथागतेन इदं विबुद्धे रत्नं पनीतम् एतेन सच्चेन सुवत्ति होतु अयं विरागम् अमृतं पनीतं यदज्जगा शक्यमुनि समाहितो न तेन धम्मेन समत्ति किञ्चिदम्पि धम्मे रत्नं पनीतम् एतेन सच्चे